पञ्चविंशः सर्गः सीता निर्वेदः। तथा तासाम् वदन्तीनाम् परुषम् दारुणम् बहु राक्षसीनामसौम्यानाम् रुरोध जनकात्मजा। एवमुक्त्वा तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामम् खादत माम् सर्वा न करिष्यामि वो वचः। सा राक्षसी मध्यगता सीता सुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन च तर्जिता। वेपते स्माधिकम् सीता विशन्ती वाङ्गमात्मनः वने यूथपरिभ्रष्टा मृगीकोकैरिवार्दिता। सात्वशोकस्य विपुलाम् शाखामालम्ब्य पुष्पिताम् चिन्तयामास शोकेन भर्तारम् भग्नमानसा। सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति। सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनाम् भयत्रस्ता विषण्ण वदनाभवत्। तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा ददृशे कम्पिनी वेणी व्यालीव परिसर्पति। सा निःश्वसन्ती दुःखार्ता शोकोपहत चेतना आर्ता व्यसृजदश्रूणी मैथिली विललापः। हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वश्रु मम कौसल्ये हा सुमित्रेति भामिनी। लोकप्रवादः सत्योऽयम् पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा। यत्राहमेवम् क्रूराभिः राक्षसीभिरिहार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता। एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नौः पूर्णा वायुवेगैरिवाहता। भर्तारम् तमपश्यन्ती राक्षसी वशमागता। सीदामि खलु शोकेन कूलम् तोयहतम् यथा तम् पद्मदलपत्राक्षम् सिंहविक्रान्तगामिनम् धन्याः पश्यन्ति मे नाथम् कृतज्ञम् प्रियवादिनम्। सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णम् विषमिवास्वाद्य दुर्लभम् मम जीवितम्। कीदृशम् तु मया पापम् पुरा जन्मान्तरे कृतम् येनेदम् प्राप्यते दुःखम् मया घोरम् सुदारुणम्। जीवितम् त्यक्तुमिच्छामि शोकेन महता वृता राक्षसीभिश्च रक्ष्यन्त्या रामो नासाद्यते मया। धिगस्तु खलु मानुष्यम् धिगस्तु परवश्यताम् न शक्यम् यत्परित्यक्तुम् आत्मच्छन्देन जीवितम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे सीता निर्वेदो नाम 25 सर्गः।